नमस्ते। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। भारतीयाः सर्वेपि अत्याघोषपूर्वं शिवरात्रिमहोत्सवम् आचरन्ति स्म। कुम्भमासस्य कृष्णपक्षत्रयोदशी रात्रावारभ्य चतुर्दशिदिनं यावत् शिवरात्रिः उल्सूयन्ते। कुम्भमासस्य एतद्दिने एव काळगूडविषपानात् मृतावस्थां प्राप्तं स्वपतिं रक्षितुमेव पार्वतीदेवी व्रतम् अन्वाचरत्। कठिनव्रतानुष्ठात् मृत्युमपि दूरीकर्तुं शक्यते इति सन्देशमपि शिवरात्रिव्रतम् अनुस्मरति च। कानडाराष्ट्रे उन्नतं कर्म वाग्दानं कृत्वा धनापहरणं कृतवन्तं वञ्चयितारं धनव्याजसहितं वित्तं प्रत्यावर्तयितुं UAE अत्युच्चन्यायालयेन निर्णयः कृतः। षण्मासस्य अन्तरे उन्नतं कर्म राष्ट्रप्रवेशादेशः विसा कर्मसम्बन्धीनि पत्राणि च दुबै आधारकर्मसङ्घेन वाग्दानं दत्तं। किन्तु 9 मासम् अतीत्यापि एतद्विषये सङ्घस्य अलम्भावात् एव केरलीयः श्री मुकुन्दन् अड्वकेट् शंसुद्दीन् करुनागपल्ली द्वारा न्यायालये व्यवहारं दत्तवान्। आशाप्रवर्तनानां क्षेम सेवनवेतनानि सुरक्षा च दृढीकरणीयः इति देशीय मनुजावकाशसङ्घः केरळसर्वकारं न्यवेदयत्। धन्यवादः।